ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि। अवत्वमम् अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचां नवशिष्यं नवपश्चातात् अवपुरस्तातात् अव उत्तरातात् अवदक्षिणातात् अवश्चोर्धातात् अवधारात् अवधातारात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वं त्वमानन्दस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वज्जायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यसि सर्वं जगदिदं त्वयि प्रत्ययति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारो नित्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ॐ भूर्भुवस्वरों गणादिपूर्व उच्चारं वर्णादि तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलिसितं दारेण रुद्रम् एतस्त्वम् अनुस्वरूपं मकार गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वरा शान्तरूपं बिन्दोरोत्तरूपं साधस्सन्धानः सही संहिता संधिः शेषा गणेश विद्या गणकऋषिः निक्षद्र गायत्री छन्दः गणपतिर्देवता ओम गण गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुद्रं च वरदं हस्ते बिभ्राणमूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तानुगन्धयुक्ताङ्ग रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्युतम् आविर्भूतं च सृष्टिदे प्रकृतः पुरुषात् परम् एवं ध्यायो नित्यं स योगिनो योगिना वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय विघ्ननाशने शिवसूताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवोचर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं तत्त्वजायते सर्वै जगदिदं तत्त्वतिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलधारास्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वयि योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम्
एतत्तव मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निःसृत् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्ते चतुर्हस्तं पाशमङ्कुशधारिणं रक्ते च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूते च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायेत् यो नित्यं स योगी योगिनां वरः। नमो व्रातपते नमो गणपते नमः प्रमथपते नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। मीनाताई महाजन। मीनाताई ठीक है। मीनू दीदी आप बोलेंगे? ओम नमस्ते गणपते त्वमेव प्रत्यक्षं त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्तं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमं शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वम् आनन्दमयस्तं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं त्वत्तो जायते सर्वै जगदिदं त्वत्ततिष्ठति सर्वै जगदिदं त्वयि लयमिष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरों गणादीन् पूर्वमुच्चार्य वर्दादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रिद्धम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः शैषा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता ॐ गं गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्ते चतुर्हस्तं पाशुमङ्कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओप्पो कौन है? OPPO-A3। जय श्री कृष्ण। जय श्री कृष्ण दादा। हाँ कौन है? मी सौ सीमा तुमचा आवाज नीट येत नाही येते। आवाज येतोय ना? आता येतोय? हाँ हाँ नेटवर्क प्रॉब्लेम बर बर तो बर मी सुरू करू का मग? हो गया ताई।
नमो व्रातपते ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविद ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वं वाम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं तत्त्वो जायते सर्वै जगदिदं तत्त्व सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभाः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरोम् गणादिपूर्वमुच्चारणं वर्णान्तरम् अनुस्वार परतरः अर्धे दुरसितं तारेण रुद्रम् एतत्त्वमनुष्यरूपं गकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दु उत्तररूपं नादं सन्धा संहिता संधिः शेषा गणेश विद्या कणिकऋषिः निश्चुत गायत्री छन्दः गणपतिर्देवता ओम गण गणपते नमः एकदन्ताय धीमहि वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तय चतुर्हस्तं पाशअङ्कुशधारिणं हृदय च वरदं हस्ते बिभ्राममुषकध्वजं रक्तलोधरं शूर्पकर्णकप्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पनं देवै जगत्कारणमुच्यतम् आविर्भूतै च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवै ध्यायति यो नित्यं स योगी योगिनावरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। मीनाताई महाजन. जय श्री कृष्ण दादा. हा जय श्री कृष्ण ताई घ्या. पहिले लावा ना. हो जय श्री कृष्ण. ओम नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय स्वं चिन्मयः त्वम् आनन्दमय त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं त्वत्तो जायते सर्वै जगदिदं त्वत्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम्
गणादिं पुरमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारं पुररूपम् अकारो मध्यमरूपम् अनुस्वार क्षान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता संधिः सैषां गणेश विद्या गणकृषिः निश्चिद्र गायत्री छन्दः गणपतिर्देवता ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तै चतुर्हस्तं पाशङ्कुशधारिणं रदं च वर्दं हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतै च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायन्त्योत्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्री वरदमूर्तये नमो नमः। जिजाबाई ताई पाटील म्हणणार का ताई? हँड रेस तर केलाय. ताई एकदाच क्लिक करा. तुम्ही म्यूट होत आहे सारख्या. ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं वृत्तवच्विं सत्यवच्विं अवत्वामम् अववक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुच्चा नवमं शिष्यम् अवपश्चातात अवपुरस्तात् अवोत्तरातात अवदक्षिणातात अवचोर्धातात अवधातारातात सर्वतो मां पाहि पाहि समान्तात् त्वां वाङ्मया त्वां चिन्मयाः त्वामानन्दस्त्वं ब्रह्ममयाः त्वं सच्चिदानन्दो-द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभाः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारिणस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म पूर्वं सरो गणादि पूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वारं परतरहम् अर्धे दूलसितं तारण्यरुद्वम् एतत्तत्त्वं मनुष्यरूपं गकारा पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारच्चात्यान्तरूपं बिन्दुत्तरूपं नादां सन्धानं सहिता संधिः शेषगणेश विद्या गणक ऋषिः नृच गायत्री छन्दः गणपति देवता। ओम गणपतये नमः। एकदन्ताय विद्महि वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशङ्कुशं धारिणं रजतवर्धं हस्तिविभ्राम्नं मुषकध्वजं रक्तलम्बोदरशूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पिन देव जगत्कार्यमुच्यतम् अविर्भूत्यं च सृष्ट्यादौ प्रकृते पुरुषोत्तमं
एव ध्यायान्ति यो नित्यस योगी योगिनावरः। नमो व्रतपतये नमो गणपतये नमो प्रथमपतये नमस्ते तु अस्तु लंबोदराय एकदन्ताय विघ्ननाशेन शिवसूताय श्रीवरदमूर्तये नमः। श्री ओम गण रमाकांत दादा हो सुरू करू. हो दादा. व्हिडिओ सुरू झाला ना. हो झालं दादा. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अत्वं वाम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानवं शिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयसं चिन्मयः त्वमानन्दमयसं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वै जगदं तत्त्वो जायते सर्वै जगदं तत्त्वस्तिष्ठति सर्वै जगदं तत्त्वस्त्वयि लयमेष्यति सर्वं जगदं त्वयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं बिन्दुरुत काय झालं दादा? ती खालची ओळ झाली नाही ना. गुणत्रयातीता त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं. अग्नि चंद्रमास्तं ब्रह्म भूर्भुवस्वरं गणादिं पुरमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतर अर्धेन्द्रसीतं तारेण रुद्धम् एतत्त्वं मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादः संधानं संहिता संधि सैषा गणेश विद्या गणकः ऋषिः निचृत गायत्री छंदः गणपतिर्देवता. ओम गणपते नमः. एकदन्ताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्. एकदन्तं चतुर्हस्तं पाश्मं कुशधारिणं रदं च वरदं हस्तर्बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पनं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. मीनाताई महाजन. जय श्री कृष्ण दादा. जय श्री कृष्ण ताई. घ्या. परत म्हटलं चालेल ना? हो आज बरेच जण नाही आले. नेटचा प्रॉब्लेम आहे. हो. जय श्री कृष्ण. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मा नित्यं ऋतं वच्मि सत्यं वच्मि
अवत्वं माम् अवोक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचान् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सरतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वे जगदिदं त्वत्तो जायते सर्वे जगदिदं त्वत्तिष्ठति सर्वे जगदिदं त्वयि लयमेष्यति सर्वे जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारो स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पुरमुच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तायेन रुद्धम् एतत्तव मनुस्वरूपं गकारं पुररूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तरूपं नादसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणक ऋषिः निश्चिद् गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्ते चतुर्हस्तं पाशङ्कुशधारिणं हृदयं च वरदं हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिन देवै जगत्कारणमच्युतम् आविर्भूतैः च सृष्ट्यादौ प्रक्ते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमो नमः। जय श्री जय श्री कृष्ण दाई। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवालोचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्यात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं त्वत्तो जायते सर्वै जगदिदं त्वत्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्तव मनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्य आन्तिरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं
भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतै सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। अनिता ताई, जय श्री कृष्ण. जय श्री कृष्ण ताई. आता 21वा आहे. हा, तर तुम्ही सुरुवातीपासून शेवटपर्यंत म्हणा. घ्या. 1 मिनिट लावतो. हा, ते तो पाठचा दिवा खूप येतोय, प्रखर येतोय. तुम्ही एकदम वर येतोय हा. छतावर. बरं ठीक आहे. आता बघा ते कसं. ठीक आहे. तो पाठचा बिलकुल. दिवा खूप येतो. बरं ठीक आहे, घ्या ते. ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं करतासि तमेव केवलं धरतासि तमेव केवलं हरतासि तमेव सर्वं खल्विन्दं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अपश्चातात् अपयस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वयि चिन्मय त्वमानन्दमय त्वं ब्रह्मय त्वं सच्चिदानन्दा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयोऽसि सर्वै जगदिदं तत्त्वो जायते सर्वै जगदिदं तत्त्वो तिष्ठति सर्वै जगदिदं त्वयि लयमीश सर्वै जगदिदं त्वयि प्रतीति त्वं भूमिरापो नलो निलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वा योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा स्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणादिं पूर्वमुच्चार्य वर्णादिं त्वदनन्तरम् अनुस्वार परतः अर्धेन्दुलसितं तारेण रुद्धमेतत्त्वमनुस्वरूपं ककारो पूर्वरूप अकारो मध्यमरूपम् अनुस्वार चान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः शैषा गणेश विद्या गणकऋषिः निचरुत गायत्री छन्दः श्री महागणपतिर्देवता ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्ते चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवस्तुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षयोधिते स ब्रह्मभूयाय कल्पते स सर्वविघ्ने स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति साय प्रातः प्रयुञ्जानो अपापो भवति
सर्वत्र धियानोपविघ्नो भवति धर्मार्थ काम मोक्षं च विन्दति इदमतव समशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रवर्तनाव्ययं काममधीते तन्नेन साधयेत् अनेन गणपतिमभिष्यन्ति स वाङ्मी भवति चतुर्थ्यामनश्नं जप्ति स विद्यावान् भवति स यशवान् भवति इत्य अथर्वणवाक्यं ब्रह्मचाचरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वञ्चित् फलमवाप्नोति यस्साद्य समेधभिर्यजति स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महान् च प्रतिमा सन्निधो वा जप्त्वा सिद्धो मन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत् ॐ सहनावतु सहनौ भुनक्तु सह वीर्यकर्वावहै तेजस्विनावधीतमस्तु मा विद्वेषावहै ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुषुवांसस्तनूभिः पेशेम देवहीत यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न सार्षयो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः इति श्री गणपति अथर्वशीर्ष सम्पूर्णम्।